ओम श्री सूर्य ध्यानम रक्तांबुजासन्नं शेष गुणैक सिंधुम भानुम समस्त जगतामधिपं भजामि पद्मद्वयाभयवरान् तदतं कराब्जैः माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रम् श्री सूर्य प्रणामः जपा कुसुम संकाशं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् श्री याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुक्तं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुरीरयेत् शिरो मे भास्करः पातु ललाटे मेतिद्युतिः नेत्रे दिनमणिः पातृ श्रवणे वासरेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति इति श्रीमद्यावल्क्यमुनिविरचितं सूर्यकवचं स्तोत्रं सम्पूर्णम्। ओम श्री सूर्य ध्यानम रक्तांबुजासन्नं शेष गुणैक सिंधुम भानुम समस्त जगतामधिपं भजामि पद्मद्वयाभयवरान् तदतं कराब्जैः माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रम् श्री सूर्य प्रणामः जपा कुसुम संकाशं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् श्री याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुक्तं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुरीरयेत् शिरो मे भास्करः पातु ललाटे मेतिद्युतिः नेत्रे दिनमणिः पातृ श्रवणे वासरेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति इति श्रीमद्यावल्क्यमुनिविरचितं सूर्यकवचं स्तोत्रं सम्पूर्णम्। ओम श्री सूर्य ध्यानम
रक्ताम्बुजासन्नं शेषगुणैकसिन्धुं भानुं समस्तजगतामधिपं भजामि पद्मद्वयाभयवरान् तदतं कराब्जैः माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रम् श्रीसूर्यप्रणामः जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् श्रीयाज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुक्तं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुरीरयेत् शिरो मे भास्करः पातु ललाटे मेतिद्युतिः नेत्रे दिनमणिः पातृ श्रवणे वासरेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति इति श्रीमाद्यावल्क्यमुनिविरचितं सूर्यकवचं स्तोत्रं सम्पूर्णम्। ॐ श्री सूर्य ध्यानम् रक्ताम्बुजासन्नं शेषगुणैकसिन्धुं भानुं समस्तजगतामधिपं भजामि पद्मद्वयाभयवरान् तदतं कराब्जैः माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रम् श्रीसूर्यप्रणामः जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् श्रीयाज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुक्तं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुरीरयेत् शिरो मे भास्करः पातु ललाटे मेतिद्युतिः नेत्रे दिनमणिः पातृ श्रवणे वासरेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति इति श्रीमाद्यावल्क्यमुनिविरचितं सूर्यकवचं स्तोत्रं सम्पूर्णम्। ॐ श्री सूर्य ध्यानम् रक्ताम्बुजासन्नं शेषगुणैकसिन्धुं भानुं समस्तजगतामधिपं भजामि
पद्मद्वयाभयवरान् तदतं कराब्जैः माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रम् श्रीसूर्यप्रणामः जपा कुसुम संकाशं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् श्रीयाज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुक्तं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुरीरयेत् शिरो मे भास्करः पातु ललाटे मेऽतिद्युतिः नेत्रे दिनमणिः पातृ श्रवणे वासरेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगम सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति इति श्रीमाद्यावल्क्यमुनिविरचितं सूर्यकवचं स्तोत्रं सम्पूर्णम्। ॐ श्री सूर्य ध्यानम् रक्ताम्बुजासन्नं शेषगुणैकसिन्धुं भानुं समस्तजगतामधिपं भजामि पद्मद्वयाभयवरान् तदतं कराब्जैः माणिक्यमौलिमरुणाङ्गरुचिं त्रिनेत्रम् श्रीसूर्यप्रणामः जपा कुसुम संकाशं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् श्रीयाज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरोग्यदं दिव्यं सर्वसौभाग्यदायकं दैदीप्यमानं मुक्तं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुरीरयेत् शिरो मे भास्करः पातु ललाटे मेऽतिद्युतिः नेत्रे दिनमणिः पातृ श्रवणे वासरेश्वरः घ्राणं धर्मघ्रणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं मे सुरवन्दितः स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगम सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भोर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति इति श्रीमाद्यावल्क्यमुनिविरचितं सूर्यकवचं स्तोत्रं सम्पूर्णम्।